శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే. ప్రేక్షకులందరికీ మా హృదయపూర్వక నమస్కారాలు, స్వాగతం సుస్వాగతం. ఈ ప్రసారం మన ఎంబీసీ ఛానల్ పైన. మీకు తెలిసినట్టుగానే గత మాసం మన మారిషస్ తెలుగు మహాసభ సభ్యులందరూ ఎంతో ఘనంగా శ్రీ రామ భజన మహోత్సవం ఏర్పాటు చేశారు. పడండి నేటి కార్యక్రమంలో చూద్దాం ఈ రామ భజన మహోత్సవం. अद्य
अवशिष्टायां शूरदोस्यां शूरदो ब्रह्माण्डनायकस्य परमेश्वराप्रीत्यर्थं श्रीलक्ष्मी पद्मावती समेतस्य श्री वेंकटेश्वर स्वामी नमो नमः आराधनं च करिष्ये तदङ्गध्यानम् ॐ क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाकीर्तासनस्फटिकमणिनेभ्रे मौक्तिके मण्डिताङ्गा शुभ्रेण प्रेरणप्रेणुपरिविरचिते मुक्तवीर्योत्सवर्षे आनन्दिना पुण्याधरिणमेकशङ्खपादिमुकुन्दः गोपालो यस्य नाभिर्वीरस्वरनिरश्चन्द्रसूर्योचनेत्रे कर्णावासशिरोयोरुगमान्विदहनु यस्य वास्तेयमट्भिः अन्तस्तं यस्य विश्वं सुरनरकगोगिकन्वर्तते चित्रं रम्यते तं त्रिपुरभूषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहि तन्नोऽस्य प्रचोदयात् काञ्चनाय विद्महे नीराभासाय धीमहि तन्नो श्रीनिवासः प्रचोदयात् आदिवेद विद्महे विष्णुभट्टेश धीमहि तन्नो लक्ष्मी प्रचोदयात् आदिवेद विद्महे भूषज्ञेश धीमहि तन्नो नील प्रचोदयात् दुर्गाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् श्रीलक्ष्मी पद्मावती समेतस्य श्री वेंकटेश्वर स्वामी नमो नमः ध्यानं समर्पयामि इदं विष्णुर्विचक्रमे त्रिधान्तरे परं समूढमस्य वाहं सुरे मावाहयामि प्रतग्विष्णुं सवरियायां भ्रमणोदीपाकुचरोगीश्यः आसनं समर्पयामि त्रीणिमण्डलचक्रमे विष्णुर्गोपालाभ्यः ततो धर्माधिकार्यं पाद्यं समर्पयामि आमावाजस्सर्वधावीजगम्या पृथिवी विश्वशम्भो आमखण्डं विद्यमातमसंसदात्माय गम्यात् अस्तर्योर्यं समर्पयामि तन्नो देवी रविष्टया भूभवन्तु वीतये शम्यो रविस्सरमण्डोनः आचमन्यं समर्पयामि विषेद्भोज्येत्वा वायवस्सो वायवस्सदेवो वत्सविदा प्रार्पयतु शेषातवाय कर्मणा उद्दोषकस्नानं समर्पयामि स्नानानन्तरम् आचमन्यं समर्पयामि अस्य श्रीलक्ष्मी पद्मावती समेतस्य श्री वेंकटेश्वर स्वामी नमो नमः लोकं समर्पयामि वस्त्रायुक्तं समर्पयामि उत्तरं समर्पयामि ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नामं समर्पयामि इदं विष्णुर्विचक्रमे त्रिधान्तरे पदं समूढमस्य वाहं सुरे यज्ञोपवीतं समर्पयामि खण्डद्वारां दुरादर्शां नित्यपुष्टां कलेशिनीं स्वरेकुं सर्वभूतानां दामिहोपवयस्यां खण्डाधारयामि कुङ्कुमारे समर्पयामि हरिद्रकुङ्कुम समर्पयामि तद्विष्णो परमं परं सदा पश्यन्ति सूर्यः दिरेव चक्षुरार्धम् अस्यास्त्रे लक्ष्मी पद्मावती समेतस्य वेंकटेश्वर स्वामी नमो नमः सुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि गोविन्द गोविन्द अस्य श्री भगवतो नारायणस्य श्री ब्रह्माण्डनायकस्य श्री लक्ष्मी पद्मावती श्री वेंकटेश्वर स्वामिनाभ्यो नमः अनुग्रहप्रसासिद्ध्यर्थं स्वामिनः प्रीत्यर्थं विशेष अष्टोत्तर शतनामाचरभुजाङ्गरिष्ये ओम श्री वेंकटेशाय नमः ओम शेषात्मजाय नमः ओम ऋषभद्गोचराय नमः ओम विष्णवे नमः ओम सदञ्जनगिरीशाय नमः ओम वृषाद्विपतये नमः ओम वेदपुत्रगिरीशाय नमः ओम सरस्वामितनुषे नमः ओम कुमारकल्पसेव्याय नमः ओम वज्रद्रविषाय नमः ओम सुलक्षणा सुकन्यस्तसेना सत्यधराय नमाय ओम पद्मनाभाय नमः ओम सदा वायुस्तुताय नमः ओम शक्तवैकुण्ठदेवकाय नमः ओम गिरिपूजाभ्यां नमः ओम
हरिचंदन गोत्रेंद्र स्वामिने नमः शंखराजस्य प्राप्ति विषयाय नमः वसु परिचरत्रात्रे नमः कृष्णाय नमः मत्ति कन्या परिष्कृत पक्षिये नमः वेंकटाय नमः सरकारि महाय विष्णाय नमः देवजित प्रमुखानंद दैत्य संघ प्रधाने नमः श्वेतद्वीपन सम्मक्त पूजतांगाय नमः श्वेतद्वीपन सम्मतां पूजाय नमः विष्णवे नमः मत्सुधनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः जिष्णवे नमः वशत्काराय नमः दामोदराय नमः वृषाकपे नमः आदिदेवाय नमः द्वितीयसुताय नमः पुंडरीकाय नमः परानंदाय नमः परमात्मने नमः परात्मनाय नमः परसधारणे नमः विस्वात्मने नमः कृष्णाय नमः कलिमलापहारणे नमः कौस्तुभोद्भासोरस्काय नमः नराय नमः नारायणाय नमः हरे नमः हराय नमः स्वामिने नमः वैकुंठाय नमः विष्णुभगाय नमः ऋषिकेशाय नमः प्रमेयाय नमः आत्मने नमः वराहाय नमः धरणीधराय नमः धर्मेशाय नमः धरणीनाथाय नमः धर्मवृतांबराय नमः ध्येयाय नमः सहस्रशेषाय नमः पुरुषाय नमः सहस्राक्षाय नमः सहस्रपादे नमः सर्वगाय नमः सर्विदे नमः शरण्याय नमः साधुवल्लभाय नमः कौसल्यानंदनाय नमः श्रीमते नमः रक्षकुल विनाशकाय नमः जगत्कर्ताय नमः जगद्दत्ताय नमः जगज्जेताय नमः जनात्मयाय नमः जानकीवल्लभाय नमः देवाय नमः जय रूपाय नमः जय ईश्वराय नमः क्षीराब्धि वासने नमः क्षीराब्धयावल्लभाय नमः शेषशायिने नमः पन्नगारि वाहनाय नमः विष्णुसहस्रे नमः माधवाय नमः मधुरानाथाय नमः मुकुंदाय नमः मोहनासनाय नमः दैत्यारणे नमः पुंडरीकाक्षाय नमः अच्युताय नमः मधुसूदनाय नमः सोमसूर्याग्नेय नमः नृसिंहाय नमः भक्तवत्सलाय नमः नित्याय नमः निरामयाय नमः शुद्धाय नमः नरदेवाय नमः जगत्प्रभुवे नमः हयग्रीवाय नमः चित्रवे नमः उपेन्द्राय नमः रुक्मिणीपतये नमः श्रीशाय नमः सर्वाधाराय नमः सनातनाय नमः सौम्याय नमः सौम्यप्रदाय नमः सृष्टे नमः विश्वक्सेनाय नमः जनार्दनाय नमः यशोदात्मनाय नमः योगिने नमः योगशास्त्रपरायणाय नमः रुद्रात्मकाय नमः रुद्रमूर्तये नमः प्रागवाय नमः मधुसूदनाय नमः मधुवेस्ते नमः सर्वपापनाय नमः पुण्याय नमः अमिततेजसे नमः दुःखनाशनाय नमः दारिद्र्यनाशनाय नमः दुर्भाग्यनाशनाय नमः सुमर्तनाय नमः सर्वज्ञाय सौम्याय नमः महापातकनाशनाय विपन्नाशनाय नमः भगवताय नमः श्रीनिवासाय नमः श्रीवेंकटाय नमः श्री श्रीनिवास परब्रह्मणे नमः श्री लक्ष्मी पद्मावती संश्री वेंकटेश्वर स्वामिभ्यो नमः नानाविध परिमल पत्र पुष्पक्षतष्टोत्तर शतनामार्चन पूजान् समर्पयामि परो मात्रे धूपं धूपमाग्रापयामि परो मात्रया तन्वा बुधानानते महित्वमन्वश्रमन्ति भयते विद्मरजसि प्रदेव्यात् विष्णो देवत्वं परमस्य विच्छेद श्री लक्ष्मी पद्मावती संस्कृति वेंकटेश्वर स्वामिभ्यो नमः धूपमाग्रापयामि दीपं दर्शयामि हिरण्यपात्रं मधोः पूर्णं ददाति महव्योसानेति एकदा ब्रह्मणं भारति एकदा यजमानश्चायुष्योद्धाति श्री लक्ष्मी पद्मावती संस्कृति वेंकटेश्वर स्वामिभ्यो साक्षात् प्रत्यक्ष दीपं दर्शयामि वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् त्रिपदनाथाय विद्महे वेंकटेशाय धीमहि तन्नो श्रीनिवासः प्रचोदयात् महादेवी च विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् धनुर्धराय विद्महे सरस्वत्यै धीमहि तन्नो धरा प्रचोदयात् श्रीभूषक्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो नीला प्रचोदयात् सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नो चक्र प्रचोदयात् तत्पुरुषाय विद्महे पाञ्चजन्याय तन्नो शंख प्रचोदयात् तत्पुरुषाय विद्महे सर्वपक्षाय धीमहि तन्नो गरुड प्रचोदयात् तत्पुरुषाय विद्महे बोधबलाय धीमहि तन्नो ध्वज प्रचोदयात् स्वस्ति प्रजाभ्यः परिपालयन्तं न्यायमार्गमहङ्गेसा गोब्राह्मणेभ्यः समस्तलोकाः समस्ताः सुखिनः भवन्तु अस्मिन् मार्गेषु देशानां प्रजानां ब्राह्मणाः सर्ववर्णानां सर्वेषां भक्तजनानां च व्याधि च निर्विघ्ना वृष्टि राज्यवधाय सर्वशान्तिरस्तु समस्त सन्मङ्गलानि भवन्तु सर्वे जनाः सुखिनः भवन्तु अस्य जमानस्य पूर्वसङ्क्रमयां पूर्वोत्तरोत्तरभस्नामधेयस्य सकुटुम्बबान्धवस्य क्षेमस्तेजराष्टैस्तावद्रस्तु विष्णुगोत्रोद्भस्य महर्षिस्तेलुगुमहासमाधेयस्य महर्षिस्तेलुगुसंस्कृतनामधेयस्य यजमानस्य महर्षिस्तेलुगु स्पीकिंग इंडियन नामधेयस्य यजमानस्य यूथ नामधेयस्य महिला समाजनामधेयस्य यजमानस्य सकुटुम्बबान्धवस्य क्षेमस्तेलुगु सर्वाभीष्ट मनोवाञ्छाप्रस्तु स्वामिनः विशेषतः अद्य दिवसे सायंकाले विशेष अखंड राम भजन महोत्सव कर्मणि निर्विघ्नेन परिसमाप्त्यर्थं सर्व कार्यक्रमेण सकल कार्य दिग्विजयार्थं सदा श्री लक्ष्मी पद्मावती संश्री वेंकटेश्वर स्वामिभ्यो नमः परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु भरत परमात्मा प्रमाणि परब्रह्म परमज्योतिं परमात्मानं मन्यते ज्योतिरहमन्नं वायुवे
इच्छामोहि महाभावं रघुवीरं महाबलं गजेन महतायान्तं रामं छत्रावतारणं तरणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिनिकृष्णादिनाम्बरौ फलमूलास्य नवरात्रौ ताप्सौ धर्मचारिणौ पुत्रौ दशरथो स्वास्ता भ्रातरौ रामलक्ष्मणौ श्रीलक्ष्मी पद्मावती संस्कृतवेङ्कटेश्वरस्मरताभ्यर्मः छत्र चामरैर्बीजयामि गोविन्द गोविन्द अश्वारोहणं गजारोहणं समस्त राजोपचारान् समर्पयामि अनयध्यान अवाहनादि षोडशोपचारोपचार नैवेद्यान् समर्पयामि भगवान् सर्वात्मकः श्री भूनिवास श्रीवेङ्कटेश्वर स्वामिताभ्यो नमः सुप्रीतः सुप्रसन्नो भवतु मुख्यो च मक्षो च मासो च वैनो सवचो च भवतु आयुरारोग्यमानस्य आयुरारोग्यष्टैस्त्रामित्रस्तज्ञानि नामयादोष न शेषान् वीराधरे क्षमस्सततं शेषशैलशिखामणे स्वस्त्यध्यापा प्रभवेश चेतनाम् स्वस्तये वायुमुपप्रभामे यस्यो विक्रमणेश्वरिच्छन्ति भूनानि विस्ताः अरोमात्रया तनुवाभ्राना न ते महित्वमन्न श्रीमन्तिः उभे एते विद्मरजसि ओम भुवः ओम शुभः ओम महः
संकर्षणाय नमः भगवान् नमः नरसिंहाय नमः कृष्णाय परब्रह्मणे नमो नमः आवजोतिरसोऽयं परं ब्रह्मा भूर्भुवस्सुवरो ओम नमो पारस्नमस्तुरी दक्षिणमद्वारा सुरविशोभनमूर्ति श्री महाविष्णुराध्याय वर्तमानस्य अद्य ब्रह्मणः द्वितीयवराधेश्वितवराहकवे वयोस्पदमन्वन्तरे कलियुगे प्रथमवारे हिन्दुमहासमुद्रे मार्षदेशे महर्षस्त्रिगुमहासभा सन्निधौ अस्मिन् श्रीविभवाडिविसङ्क्रमाणेन प्रभवाडि षष्ठिसंवत्सरान्वत्यश्री रोहिणाम संवत्सरे उत्तरायण संवत्सरेतो ज्येष्ठमासे कृष्णपक्षपात्रविदितौ शुभनक्षत्रे शुभयोगे शुभकरणे शुभमुहूर्ते शुभलग्ने मङ्गलविशेषेण विशिष्टायां शुभदोस्यां शुभदो ब्रह्माण्डनायकस्य विष्णुभूत्रोद्भवस्य अस्य यक्षमाणस्य सुमन्नामदेहस्य धर्मावंसमेतस्य नामदेहस्य सपुत्रसमेतस्य नगेश्वरनामने सपुत्रसमेतस्य योगेश्वरनामदेहस्य सपुत्रसमेतस्य देवश्रीनामदेहस्य सार्थे सह कुम्भान श्री वर्षस्त्रिगुमासभा सविवोडन्तरे क्षेमस्ते ध्वेर्देवदेवयायुः ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षास्तविनमोक्षात्मरसिद्ध्यर्थं नाटकसौभाग्यवरसिद्ध्यर्थं मनोवाङ्गवरसिद्ध्यर्थं भक्तिज्ञानवेदारोग्यसिद्ध्यर्थं जरदर्शैमभूतीनामसिद्ध्यर्थम् आदित्यादिसोमाय मङ्गलायुधाय शुक्रस्तनयस्राहवेगेतवे नवग्रहरो श्रीवामनाथं सकलभूतप्रेतसाधसागितः विमोहिनीवामनाथं सकलमन्त्रायन्त्रायन्त्रायवामनाथं सकलरोगव्याधिवामनाथं परमेश्वरबुद्धस्य श्रीरमेश्वरवेद्यर्थम् अस्या श्री अखण्डज्योते रामभजना महोत्सवकर्मणे श्री सीतारामलक्ष्मण हनुमत्सेनगोविन्दरामस्वामी नमो नमः श्री रामचन्द्रपराब्रह्मणे नमो नमः सायंकाले विशेषपूजा महाचार्येण उदपाराधनञ्चकर्षेणमुद्रास्ते विश्वक्सेना पूजाकर्मणे पुण्यभवाचकर्मणे अष्टविक्रायकर्मणे पूजाकर्मणे नरसपूजाकर्मणे अस्या श्री सीतारामलक्ष्मण हनुमत्सेनगोविन्दरामस्वामी नमो नमः अखण्डज्योते नमो नमः आराधनञ्चकर्मणे अमाचार्येण भूतमाराधनञ्चकर्षेण विश्वक्सेनपूजञ्चकरिषे ओम नमः सरस्वती नमः सरस्वती नमः श्री नमो भगवन्ते नमस्ते नमः पृथिव्ये सप्तात्मने गोपाय वेदः सत्यस्वाधातायेया तत्पुरो सर्वतायुर्वसना तवेभ्यस्ते वैष्णवेभ्यो नमो नमः ओम भगवतो वरेण्य भगवतोल्येन भगवते सा भगवदागमनागमनं भेदो भगवदाय जातो भगवद्यात्मा भगवन्नरमाविश्यामि तद्भगवान् मन्यना ओम विश्वक्सेनं सकलविगुणारोगासेन्यादिनाथं मुद्रशक्रे करदुर्गले शङ्करदौर्धानः एकस्यां सुमणिगुणं विदर्भसंशुभाक ध्यायेत दीपं दरिद्रमुदं सूत्रवत्या समेता वन्दे वैकुण्ठसेना इत्येव सूत्रवतिस्तका यत्रेकाशिकारः सन्ते वैष्णवेनत्या स्थितः विश्वक्सेनं सकलविगुणारोगासेन्यादिनाथः मुद्राशक्रे करदुर्गले शङ्करदौर्धानः एकस्यां सुमणिगुणं विदर्भसंशुभाक ध्यायेत दीपं दरिद्रमुदं सूत्रवत्या समेता ओम अग्नेयो यस्मत्त्वजा महित्वा विश्वेश्वरात्मस्तम्भो वेदान्ते सुतादिरत्नं दृश्यामशो विभुक्तनामकारिः नामनिष्ठानं दृशं धरादो अयात्पुरवान्ते व्यर्थानस्सान्तरप्रियाविष्टा सर्वभक्तानां सर्वदा धनुर्धरः गुरुसंज्ञाना सूत्रवतीय सहाय विदातरां शान्तं ओं भगवन्तां ओं विश्वक्सेनमावहयामि शान्तं आवाहयामि अरम् आवाहयामि अमितम् आवाहयामि दक्षिणसूत्रपतिमावाहयामि वामेन्द्रियमावाहयामि ओं लं हं यं रं वं सूत्रवतीय सहिता श्रीमती महाविश्वक्सेनाय महावाहयामि स्थापयामि पूजयामि अस्य श्रीमती महाविश्वक्सेनाय महासनं समर्पयामि ध्रुवस्वरत्तदुर्वैकेयं गर्भोदेवस्य महिभ्यो योनः प्रचोदयात्माद्यं समर्पयामि अस्तयोर्यं समर्पयामि उभे आत्मन्यं समर्पयामि उदोषस्नानं समर्पयामि स्नानप्रमाणचमन्यं समर्पयामि अस्य श्रीमती महाविश्वक्सेनाय महास्तायं समर्पयामि समर्पयामि ओम खण्डद्वारां द्वादशानित्योष्णां करिष्येश्वरे सर्वभूतानां भूपक्वेस्याखण्डाधारयामि अक्षरां समर्पयामि समर्पदेव्यां पुष्पाञ्जलिं समर्पयामि ओम श्रीमते महाविश्वक्सेनाय नमः
आरती करे राजा అవునండి ప్రేక్షకులారా, దుర్భాగ్యంగా మన కార్యక్రమాన్ని పూర్తి చేయడానికి సమయం సూచిస్తున్నది. మన కార్యక్రమాన్ని మీరు చూసి నచ్చిందని ఆశిస్తూ నేటి కార్యక్రమాన్ని ముగిస్తున్నాము. నమస్కారం అండి. జై శ్రీరామ్, జై తెలుగు తల్లి. ఇక్కడ మీ కృతిక మీతో సెలవు తీసుకుంటున్నది. నమస్కారం అండి.